ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। अत्र शेर् कर्तुं शक्यते वा? इट्स् नाट् अलोङ्ग् मी। पर्मिशन् इदानीमेवं अहं दत्तवान्। पुनः प्रयत्नं करोतु एकवारम्। अत्र हर्ष इति महोदय अस्ति खलु? आं महोदय। अत्र कोविदः प्रथमपाठः अत्र प्रथमः इति विसर्गमस्ति, अनन्तरं पाठः इति अस्ति। अत्र सन्धि अस्ति। किं सन्धि अत्र? कथं पठनीयं? प्रथमः पाठः वा विशेषणमस्ति वा अत्र? आम्, किम् अस्ति? प्रथम विशेषणमस्ति। न, मम प्रश्नः अत्र साधारणतया वक्तव्यं वा, अत्र किमपि विशेषणमस्ति वा? अस्तु, अहं वदामि। प्रथमः पाठः इति अत्र पा इति अस्ति। पप्प अत्र कुप्पोः कुप्पोः इति अस्ति एकं सूत्रम्। अत्र ख अस्ति चेत् रामः खादति इति वक्तव्यं। रामः खादति। अत्र विसर्गस्य स्थाने ककारः भवितव्यं। तदेव अत्र पप्प इति अस्ति चेत् एतत्तु जिह्वामूल्यः, इदानीं तु उपध्मान्यः, अतः तत्र प्रथमः पाठः इत्येव वक्तव्यम्। अस्तु, समीचीनम्। आम्, समीचीनम्। प्रथमः पाठः वदतु, एकवारं वदतु आशा भगिनी। प्रथमः पाठः। PH इति सौण्ड् अत्र आगतव्यं। प्रथमं पकारः अस्ति खलु, प्रथमपकारः अपि पकारः एव, द्वितीयपकारः PHA इति अस्ति, परन्तु अत्र एफ् सौण्ड् किं हिन्दीभाषायामेव अस्ति। संस्कृतभाषायां प्रथम PA पा एव, PHA पा एव। इदानीम् अत्र प्रथमः पाठः इति अत्र उपध्मानीयं स्थापनीयम्। जिह्वामूल्यः अस्ति, अनन्तरम् अत्र उपध्मानीयः अस्ति। जिह्वामूल्यः अस्ति चेत् ख प्रथमवर्णः द्वितीयवर्णः, अनन्तरम् अत्र उपध्मानीयः अस्ति चेत् पप्प इति वर्णद्वयम् अत्र स्तः। इदानीम् अत्र भवती पठतु। अत्र किञ्चित् किम् अत्र लोकोत्तयः इति वक्तुं शक्यते एव ऋग्वेदे। पठतु, भवती पठतु। आनो भद्रः क्रतवो यन्तु विश्वतः। अत्र भद्रा क्रतवो जिह्वामूल्य। आ इति अस्ति। आ इति हा हिमालयात् पर्यन्तम् इति अत्र एकं विषयं सूचयति। एतत् आरभ्य आ हिमालयात् कन्याकुमारी पर्यन्तम् इति वक्तुं शक्यते खलु, अतः तत्र आ इति अस्ति तावदेव। नः इति अस्ति। नः कुत्र भवति? नो, इट्स् विसर्ग सन्धि उत्वम्। नो इति अस्ति। नः इति कुत्र भवति?
न स्थाने, नो स्थाने। न न अर्थं किं कुत्र भवति? ओ ओ अर्थं कुत्र भवति? एतत् मे गुड थॉट्स कम टू अस। अस् इत्युक्ते अस्माकं कृते खलु, नो इति आम् अस्ति। अत्र दकारान्तः त्रिषु लिङ्गेषु समानः अस्मत् शब्दः अहम् आवां वयं ओ ओ मा ओ माम् आवां आम् नौ अस्मान्नः। आम् अनन्तरम् अत्र षष्टि विभक्ति किं सूचयति? मम मे आवयोः नौ अस्माकं नः। अत्र आम् विसर्गस्य अस्माकं स्थाने किं भवति? अत्र विसर्गस्य स्थाने उत्वं भवति, किन्तु इट्स् उत्वं भवति, अस्माकं अतः एव अत्र नो इति भवति। आम् अस्माकं षष्टि किं भवति? षष्टि बहुवचनम्। उत्तमं, षष्टि बहुवचनं। भद्राः, भद्राः इत्युक्ते गुड् अत्र मङ्गलम् इति अस्ति। मङ्गलम्। भद्रा भवतु, मङ्गलं भवतु इति अस्ति अत्र। कृतभोः यन्तु, कृतभोः यन्तु, यन्तु इति अस्ति, यन्तु इति अस्ति। अत्र व्याकरणविषयं ददातु। For यन्तु यन्तु कृतौ दातुं शक्यते वा? न महोदय। प्रथमं धातु किं, क्रियापदं किम्? अत्र यन्तु इति अस्ति, व्याकरणविषयं वदतु। लोट् लकार उत्तमं, लोट्। अनन्तरं यन्तु अन्तु बहुवचनं उत्तमम्, एतदपि बहुवचनं। प्रथमपुरुष यन्तु। प्रथमपुरुष, एतदपि उत्तमं। धातु किं न जाना। यः यः धातु एतदेव या इति अस्ति। या अर्थं किम्? या मीन्स् कमिङ्ग्। यत्र यत्र आम्, आगच्छति यत्र यत्र आगच्छतु किं भवति? एकनिमिषम्। एतत्तु इन् गतौ धातु अस्ति, द्रष्टुं शक्यते वा? न खलु? न अस्तु, अत्र इन् गतौ धातोः अस्ति। इन् नकारः इत् भवति, इ एव तिष्ठति अत्र। इ एव अत्र किं भवति? एति, इतः, यन्ति, एषि, इतः, इत, एमि, इवः, इमः इति अस्ति। अत्र इन् गतौ धातुः अदादिगणीय धातुः अस्ति, परस्मैपदिनः भवति। अनन्तरम् अत्र यत्र यत्र धातुः पठन्ति स्म, भू इति अस्ति। भू प्रथमपुरुषे एकवचनं किम्? भू भवति भवति। इदानीम् अत्र भू इति अस्ति, अत्र अर्थं किम्? भवति मीन्स् एक्सिस्ट्। अन्य कोऽपि? भूसत्तायां। उत्तमं। यत्र यत्र पठन्तः स्म, क्रियापदं धातुविषये पठन्ति स्म, तत् समये अत्र अर्थम् अपि ज्ञातव्यम्। भूसतायाम् इन् गतौ धातोः। अनन्तरम् अत्र इदानीम् इन् गतौ धातोः अत्र लोट् लकारे प्रथमपुरुष बहुवचनं यन्तु इत्येव वक्तव्यम्। यन्तु इति क्रमेण किं भवति चेत्, इन् गतौ धातोः लोट् लकारे प्रथमपुरुषे बहुवचनं यन्तु इत्येव वक्तव्यं खलु? तदेव अत्र नो नः इति अस्ति चेत्, नः
दकारान्तः त्रिषु लिङ्गेषु समानः अस्मत् शब्दः। एतत् अस्मत् शब्दः कुत्र भवति? No. सर्वनामशब्दः खलु? सर्वनामशब्दः। सर्वनाम शब्द अहम्, आवां, वयं, सः, तत्, किम्, एतद् बहूनि सन्ति खलु। एतत् सर्वाणि पदानि अत्र सर्वनामपदम् एव। अस्तु, इदानीं यन्तु इति दृष्टवन्तः। अनन्तरं विश्वतः, विश्वतः इति अस्ति अत्र। विश्वासं विश्वतः। मे गुड टाइम्स कम टू अस फ्रॉम ऑल साइड्स। अनन्तरम् अत्र किं भवति? प्रियबन्धोः विषये सादरं वन्दनानि। एतत् किञ्चित् अत्र दत्तमेव, भवती एव पठतु। सादरं सादरं वन्दनानि पत्रालयद्वारा संस्कृतशिक्षणं प्राप्तुं भवन्तः उत्सुकाः इति अभिनन्दामः। संस्कृतभाषा मधुरा सरला इति पुनर्वक्तव्यं नास्ति। प्रतिदिनं भाषाभ्यासं भवन्तः कुर्वन्तु। संस्कृतपुस्तकानि रामायणं महाभारतम् इत्यादिकं पठितुं प्रयत्नं च कुर्वन्तु। भाषासिद्धिः भवतां भवतु इति आशास्महे। महोदय किमपि वदति वा? भवती न श्रूयते। अत्र प्रत्येकं पदम् अत्र प्राप्तुम् इति अस्ति। प्राप्तुम् अत्र व्याकरणविषयं किम्? क्षम्यताम्, अहं म्यूट् मध्ये आसं, वदन्ती अस्मि। अस्तु, अत्र प्राप्तुम् इति तुमुन् प्राप्तुम् इति व्याकरणविषयं किम् हर्ष? तुमुन् प्रत्ययः। तुमुना तादृशं न वक्तव्यम्। अन्ततो गत्वा एव तुमुना आगच्छति। प्रथमं किं भवति? प्रथमं प्र उपसर्गपूर्वकः आप् धातोः तुमुनान्तम् इत्येव वक्तव्यं, क्रमेण वक्तव्यम्। अत्र किमपि झटिति न पठितव्यम्। सादरं वन्दनानि, सर्वेभ्यः वन्दनानि इति अस्ति। अनन्तरं पत्रद्वारा, पत्रालयद्वारा एतत् पठितव्यमेव। अनन्तरम् उत्सुकाः भवन्ति। अत्र रामायणमपि अस्ति, महाभारतमपि अस्ति। एतत् सम्यक्तया पठन्तु, इतोपि अधिकज्ञानं भवन्ति, तावदेव। एतत् समीचीनं नास्ति एव। प्रत्येकं पदं सः आदरं, सादरं, वन्दनानि, वन्दनानि। किं पदमत्र? वन्दनानि किं पदमत्र? वन्दनानि वन्दधातोः। अत्र इदानीम् अत्र वन्दनानि इति अस्ति। अत्र किम् अत्र शब्दं किं भवति? सुबन्तम् अस्ति। अतः एव नानि, फलानि, कार्याणि, वस्तूनि इति भवति। अतः तत्र वन्दनानि। वन्द इति शब्दस्य
प्रथमपुरुष बहुवचनं बहुवचनम् आम् द्वारा पत्रालय द्वारा संस्कृत विषय शिक्षणं शिक्षणं शिक्ष धातोः शिक्षणम् इति अस्ति अत्र शिक्षणम् अत्र शिक्षणम् इति अत्र किं भवति प्रत्ययं किम् अस्ति शिक्षणं द्वितीया विभक्ति न न न न शिक्षणं प्राप्तुम् अत्र शिक्षणमिति अस्ति द्वितीयविभक्ति एव अत्र शिक्ष धातोः अणम् इति अस्ति पठनं करणम् इति अस्ति खलु अत्र आम् युवोरणाकौ इति सूत्रमस्ति अतः तत्र अक नायकः गायकः अक अक इति अस्ति अनन्तरं पठनं करणम् इति अस्ति चेत् अत्र युवोरणाकौ युवोरणाकौ इति सूत्रम् अक अण इति भवति अण इति अत्र भवति अतः शिक्षणम् इति भवति प्राप्तुं प्र उपसर्गपूर्वकः आप् धातोः तुमुनान्तम् अनन्तरम् अत्र भवन्तः इति अस्ति व्याकरणविषयं किम् अन्य कोऽपि व्याकरणविषये अन्य कोऽपि अत्र किम् ऐ ओ जी एक्स् किम् अस्ति नाम किम् अत्र 1 YO G नाम प्रशान्त महोदय प्रशान्त महोदय वदतु अत्र भवन्तः इति अस्ति भवन्तः इति व्याकरण विशेष्यम् अत्र विषयः किम् अस्ति अत्र प्रशान्त महोदय अन्म्यूट् करोतु महोदय संस्कृतपुस्तकानि अत्र प्रथमम् अत्र प्रातिपदिकं किम् अस्तु अत्र ऐफोन् इति अस्ति तस्य नाम किम् ऐफोन् महोदय नमस्ते महोदय सुधा मम नाम सुधा सुधा अस्ति अस्तु भवन्तः इति पदम् अस्ति अत्र व्याकरणविषयं सूचयतु प्राप्तुं भवन्तः भूधातुः न न न न प्रातिपदिकं प्रथमं किम् एतत्तु सुबन्तम् अस्ति उत्तमम् उत्तमं भवत्येव अनन्तरम् अत्र प्रथमाविभक्ति एकवचनं बहुवचनं प्रथमपुरुषे एकवचनं वदतु भवन्तः भवान् भवन्तौ भवन्तः प्रथमपुरुष बहुवचनं भवन्तः उत्सुकाः इति उत् इति उपसर्गपूर्वकः उत्सुकाः इति अस्ति अत्र अभिनिवेशः भवन्ति एव अत्र अपि भवन्तः इति बहुवचनम् अतः उत्सुकाः इति अपि बहुवचनम् इति सुधा वदतु इति व्याकरण अव्ययम् उत्तमम् अव्ययमेव अनन्तरम् अभिनन्दामः अभिनन्दनम् अभिनन्दामः बहुवचनम् एव वदतु व्याकरणविषयं वदतु अभि उपसर्ग अस्ति महोदय अभि उपसर्गपूर्वकः नन्द नन्दामः न जानामि महोदय अत्रैव उत्तरमस्ति खलु सर्वत्र किं भवति अत्र सर्वत्र भवन्तः अपि बहुवचनम् अनन्तरं तत्र उत्सुकाः अपि बहुवचनम् अतः तत्र अभिनन्दामः एतदपि बहुवचनमेव अभि उपसर्गपूर्वकः नन्द् धातोः अनन्तरं नन्दामः
नन्दामः अत्र नन्दामः बहुवचनमेव नन्दामः उत्तमपुरुष बहुवचनं उत्तमपुरुष बहुवचनम् आं बहुवचनं महोदय नन्द इति धातुः अस्ति हम्म, अत्र समृद्धौ इति अस्ति अर्थं समृद्धौ फर्टिलिटी ओ अस्तु अभिनन्दामः इति अस्ति अनन्तरम् अत्र संस्कृतभाषा मधुरा अत्र किमर्थम् अत्र मधुरा इति अस्ति भाषा स्त्रीलिङ्गम् अस्ति उत्तमम् अतः अ, मधुरा इति पदमपि मधुरा अपि स्त्रीलिङ्गं स्त्रीलिङ्गपदम् विशेष पदानि विशेषणपदमस्ति अतः हम्म, एव मधुरः हम्म, मधुरं मधुरा इति भवति आं सरला महोदय इति अपि अस्ति एतदपि स्त्रीलिङ्गपदमेव इति आम् अव्ययपदम् अनन्तरम् अत्र पुनर्वक्तव्यं वदतु वक्तव्यम् अत्र प्रशान्त महोदय आं महोदय आं महोदय वदतु अत्र पुनर्वक्तव्यं पुनर् अत्र किं किम् उपसर्ग अस्ति पुनरिति उपसर्गमस्ति वा पुनः अन्य वक्तुं कोऽपि अव्ययमस्ति पुनरिति अव्ययमस्ति अनन्तरम् अत्र पुनः इत्येव वक्तव्यम् अनन्तरं रेपः किमर्थम् आगच्छति विसर्गस्थाने विसर्गः रेफः रेपः सन्धि रेफादेश इति अस्ति अतः तत्र पुनर् वक्तव्यं वत् धातो वच् धातो एव वच् इति अस्ति परन्तु अत्र किमर्थम् अत्र ककारः आगच्छति वच् एव धातु खलु कोऽपि जानन्ति वा केऽपि जानन्ति वा अस्तु अहं वदामि पुनर्वक्तव्यं वच् धातुः चोः कुः इति सूत्रमस्ति चोः यत्र यत्र पाठः चलन्ति तत् समये सर्वेभ्यः समीपे पुरतः अत्र करपत्रम् अनन्तरम् अत्र लेखनी अपि भवितव्यम् अत्र झटिति लिखतु वक्तव्यं वच् धातोः चकारस्य स्थाने ककारः भवति केन सूत्रेण चोः कुः इति सूत्रेण एव चकारः क्रमेण भवति चार्वर्गः पञ्चवर्णः सन्ति अनन्तरं ख वर्गः पञ्चवर्णः सन्ति क्रमेण च ख द्वितीय प्रथम चकारस्य स्थाने प्रथम ककारः द्वितीय चकारस्य स्थाने द्वितीय ककारः क्रमेण आगच्छति सूत्रं किम् सूत्रं किम् चोः कुः अत्र अहं दर्शयिष्यामि आं महोदय अत्र न दृश्यते एकनिमिषम् अहं शेर् न कृतम् इतः पर्यन्तं शेर् किं भवति किं वच् धातु खलु अत्र द्रष्टुं शक्यते वा आं महोदय अत्र पश्यतु चोः कुः इति अस्ति सूत्रं इदानीं द्रष्टुं शक्यते खलु चोः कुः इति आं दृश्यते सूत्रसङ्ख्या 8 to 30 अस्ति सूत्रसङ्ख्या 8 to 30 अत्र पश्यतु चावर्ग अत्र सुधा भगिनी एव पठतु पठितुं शक्यते वा आं महोदय पठतु नीलवर्णः अस्ति खलु एतत् पठतु ओ माय गॉड अस्तु हर्षा पठतु आम् च वर्गीय वर्णस्य
पदान्ते उत् झल् वर्णे न न उत परे उत नास्ति उत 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 पदान्ते उत झल् वर्णे परे क वर्गादेशः भवति। का वर्गादेशः अत्र सन्धि किम् अभवत् वर्ग अधिकम् आदेशः सो सवर्णदीर्घसन्धि। आम् सूत्रं सूत्रम् सूत्रं अ वयं आ वयं सूत्राणां द्वारा न पठितवन्तः महोदय एतावत्पर्यन्तम् आवश्यकम् अस्ति वा नास्ति वा न आवश्यकम् इच्छा अस्ति चेत् छात्राणाम् इच्छा अस्ति चेत् पाठयतु नो चेत् अस्तु अत्र अत्र सूत्रसहितं पठितुम् इच्छति वा अग्रे गन्तुम् इच्छति वा छात्राः विषये भवतु वदतु अत्र हर्षा भगिनी सुधा प्रशान्त् अत्र सूत्रसहितं पठितुम् इच्छन्ति वा झटिति अत्र आम्। गन्तुं शक्यते वा आम् आम् इत्युक्ते सूत्रं पठितुम् इच्छति। इच्छन्ति अस्तु अतः एव अत्र चा वर्ग आदेशः इत्युक्ते अकः सवर्णे दीर्घः इति सूत्रमस्ति एतत् सूत्रेण एव अत्र सवर्णदीर्घसन्धिः भवति मम इच्छा किम् अस्ति चेत् यत्र यत्र पठितुम् आरब्धाः स्म आरब्धः भवन्ति तत्र क्रमेण पूर्णतया पठितव्यं खलु आम् किम् अस्ति रामः इति शब्दमस्ति चेत् राम इति प्रातिपदिकम् अस्ति अत्र रामः इति कथम् आगच्छति इति विवक्षा अस्ति वा नास्ति वा आशा अस्ति खलु आम् रामः आम् अत्र आगच्छतु इत्येव वक्तव्यं रामौ आगच्छतु इत्येव वक्तव्यं रामाः आगच्छन्तु इत्येव वक्तव्यम् अत्र रामः इति पदं कथम् आगच्छति इति द्रष्टव्यं खलु अत्र राम इति शब्दः अस्ति अनन्तरं सु जस् अमौट् शस् टाभ्यां यस् नेभ्यां यस् इति अत्र 21 सुबन्तप्रत्ययाः सन्ति अत्र सु इत्यस्य सो इति अस्ति अत्र विसर्गः अनन्तरम् उपरि अत्र अनुनासिक बिन्दुः अस्ति एतत् इत् भवति केन सूत्रेण इत्युक्ते अत्र उपदेश अज अनुनासिक इत् इत्यनेनैव इत् भवति अनन्तरं सकारः तिष्ठति सकारस्य स्थाने ससजुषोरुः इति भवति ससजुषोरुः इत्यनेन ऋत्वं भवति अनन्तरं करवसानयोर्विसर्जनीयः इति अस्ति इत्यनेन अत्र विसर्गः भवति अन्ततो गत्वा एव रामः इति भवति अन्ततो गत्वा एव रामः इति पदमस्ति समीचीनं वा तादृशमेव पठनीयम् रामः इति पदमस्ति अहं जानामि अस्तु जानन्ति चेत् अत्र क्रमः भवतु क्रमः वदतु इति वक्तव्यं चेत् इति कोऽपि पृच्छन्ति चेत् अहं कोविदा अनन्तरम् अत्र प्रवेशः परिचयः शिक्षा कोविदा एतत् सर्वाणि अत्र मम पत्रालयं द्वारा मम उत्तीर्णाः भवन्ति अतः अहं सर्वं जानामि इति वक्तुं न शक्यते एव किञ्चित् इतोपि प्रयत्नं करणीयमेव यत्र यत्र प्रयत्नम् अस्ति तत्र तत्र एव साधकः भवन्ति मया पठितुं शक्यते एव अत्र अक्षराणि अहं जानामि एव अत्र मागेश्वराणि सूत्राणि इति अहं न जानामि परन्तु संस्कृतं पठितुं शक्यते किं प्रयोजनम् एतत् प्रथमः अत्र पादः पुरतः स्थापनार्थम् उत्सुकाः भवन्ति चेत् अत्र समीचीनतया पृथक् पृथक्तया एकम् एकं पदम् अत्र स्वीकृत्य
अत्र विग्रहं करणीयमेव, विग्रहं करणीयमेव, अनन्तरमेव समासः पठितव्यं, तद्धितं पठितव्यं। विनतायाः अपत्यं पुमान् वैनतेयः इति तद्धितपदमस्ति अत्र। वि एव अस्ति। किमर्थम् अत्र वै इति भवति? इकारस्य स्थाने ऐकारः केन सूत्रेण भवति? तद्धितेषु वचामादेः इति अस्ति। अत्र चिन्ता मास्तु। गत 5 वर्षाणि 15 years I am learning Sanskrit. अत्र पृथक् मम आचार्यः तादृशमेव अत्र शिक्षणं कृतवन्तः। बहवः जनाः अत्र बहवः इतः पर्यन्तं 48 एग्जामिनेशन् मया कृतमेव संस्कृतभाषायाम्। अनन्तरम् अत्र बहवः इण्डिया मध्ये किं किं पाठशाला अस्ति, सर्वत्र मम परीक्षा उत्तीर्णाः एव, उत्सुकाः एव, अत्र उत्साहम् अस्ति चेत् एव एतत् करणीयमेव। इदानीम् अत्र त्यजतु। इदानीं चा वर्गीयवर्णस्य पदान्ते उत जल्वर्णे परे का वर्ग आदेशः भवति? अत्र क्रमेण भवति। चा इति अस्ति चेत् प्रथमवर्णः किं? का वर्णः आदेशः भवति? का एव। इदानीं क्रमेण भवति। चा वर्गस्य द्वितीयवर्णः किं? चा अस्ति चेत् अत्र जानन्ति वा, लेखनीयं वा? छ द्वितीयवर्ण। अहं क्रमेण भवन्ति खलु। क्रमेण इत्युक्ते 4 वर्णाः सन्ति। छ छ ज झ इति अस्ति। अत्र अपि छ इति अस्ति। द्वितीयवर्णः महाप्राणः अस्ति। अतः तत्र महाप्राणः इति नाभिकमलात् आगन्तव्यमेव छ इति। अनन्तरं ज साधारणतया वक्तव्यम्। अनन्तरं 4 वर्णः महाप्राणः, अतः तत्र छ इति अस्ति। इदानीं पश्यतु, अत्र द्रष्टुं शक्यते? आं महोदय। इदानीम् अत्र चा वर्गः अस्ति। चा अस्ति। अनन्तरं द्वितीयचकारः च अस्ति। अनन्तरं ज अस्ति। अनन्तरं ज अस्ति। ज। इदानीम् अत्र क्रमेण भवितव्यं। किं? च स्थाने क, अनन्तरं ख, अनन्तरं क ख ग, अनन्तरं ग। एतत् एव क्रमेण भवति। एतत् केन सूत्रेण भवति? चोकुः चोः कुः कुः इति सूत्रेण एव अत्र क्रमेण भवति। अतः एव वच् इति धातु वक् इति भवति। समीचीनम्? अनन्तरं वक्तव्यम् इति अस्ति। वक्तव्यम्, तव्यत्। उत्तमं। तव्यत्
वक्तव्यम् इति तव्यत् भवति। अतः किं भवति? पुनर् इति अस्ति, पुनः इति अस्ति। पुनः इति अव्ययपदं, वच् धातोः अत्र तव्यत् इति प्रत्ययमस्ति। अनन्तरं नास्ति, न अस्ति, अत्रापि अकः सवर्णे दीर्घः इति अस्ति। अकः सवर्णे दीर्घः अत्र सवर्णसन्धिः भूत्वा अस्ति इति भवति। अस्ति इति पदं कुत्र भवति? एतदपि धातु एव खलु। अस्ति, सः, सन्ति, जानन्ति वा धातुपाठः? अस् धातुः। असभुवि धातोः, अस् दास्तु, अस् अस भुवि धातोः एव। आम् महोदय। अस भुवि धातोः इति गति दीप्त्यादेषु एतत् एकनिमिषम्। असभुवि धातोः असभुवि धातोः अस्ति, स्तः, सन्ति, अनन्तरम् अत्र द्रष्टुं शक्यते वा? आम्। पठतु। अत्र किमस्ति अत्र? प्रशान्त महोदय पठतु, धातु पूर्णतया पठतु। अस्ति, स्तः, सन्ति, असि, स्तः, स्तः, अस्मि, स्वः, स्मः। अत्र एतत् स्तः प्रथमवर्णः, अतः तत्र स्तः एव वक्तव्यम्। अनन्तरम् इदानीं द्वितीयवर्णः महाप्राणः, अतः स्तः इति वक्तव्यम्। अत्र उच्चारणं समीचीनतया भवितव्यमेव। प्रथमवर्णः द्वितीयवर्णः विषये किमपि भेदः नास्ति चेत् अत्र संस्कृतपठनार्थं किञ्चित् क्लेशः भवति एव। अस्ति, स्तः, स्तन्ति, अनन्तरम् असि, स्तः इति महाप्राणः बहिः आगन्तव्यं, नाभिकमलात् बहिः आगन्तव्यम्। एतदेव अत्र। इदानीं करपत्रं प्रति गच्छेम। अस्तु। इदानीं प्रतिदिनम् एतदपि अव्ययपदमस्ति। अनन्तरं भाषाभ्यासं, भाषाभ्यासम्, अत्रापि सवर्णदीर्घः सन्ति, भवन्तः इदानीमेव दृष्टवन्तः। अनन्तरं कुर्वन्तु इति भवान् एव वदतु। कुर्वन्तु इति व्याकरणविषयं वदतु। बहुवचनः धातु किम्? करोति, कुरु धातोः। कुरु। कुरु धातु अत्र डुकुरुञ्च् करणे इति अस्ति। डुकुरुञ्च् करणे डु इति अस्ति। अत्र आदिर् डवः इत्यनेन एव अत्र डु इति भवति। अनन्तरम् अत्र ञकारः भवति, अन्तिमवर्णः। अहलन्त्यं तस्य लोपः इत्यनेन अपि एतत् इति भवति। मध्ये किं तिष्ठति अत्र? द्रष्टुं न शक्यते वा? अस्तु, अहं सूचयिष्यामि। इदानीं द्रष्टुं शक्यते खलु? अत्र डुक्रेञ्च् करणे इति अस्ति। डुक्रेञ्च् करणे डु इति कालक्रमेण एतत् सूत्रं पठितुं शक्यते एव। इदानीं भीतः मास्तु। संस्कृतविषये किमर्थम् अत्र सूत्रविषयं न गच्छन्ति चेत् अत्र छात्राः झटिति धावन्तः, ओ बहूनि सूत्राणि अस्ति वा, एतत् संस्कृतं बहु कठिनमस्ति, अतः अहम् आगन्तुं न शक्नोमि, मेलनार्थम् अहं न इच्छामि, बहवः कार्याणि सन्ति इति
अत्र भीतः सन्ति। इच्छा अस्ति चेत् एव संस्कृतपाठं बहु उन्नतरूपेण अवगन्तुं शक्यते एव। विवक्षा अस्ति चेतेव अत्र भवन्तः कृते एतत् पाठः बहु क्लिष्टकरं भवति, बहूनि सूत्राणि सन्ति, अग्रिमवर्गे अहं न आगन्तुं शक्यते इति कोऽपि मनसि चिन्तयति वा? महोदय, मम कृते सूत्राणि कष्टमेव इति अहं मन्ये। वयं इतः पूर्वं सूत्राणि न अधीतवन्तः, अतः प्रत्येकं पदं स्वीकृत्य पदस्य यदा भवती सूत्रस्य विवरणं ददाति, मया अवगन्तुं क्लेशः भवति। अतः त्यक्तव्यं खलु? त्यक्तव्यं, मम कृते अधिकक्लेशः अस्ति, अहं न अवगन्तुं एतत् झटिति अवगन्तुं झटिति न आगच्छति एव, कालक्रमेण एव आगच्छति। न महोदय, सूत्रस्य पठनम् इतः पूर्वं वयं कोऽपि न कृतवन्तः, अतः एव क्लेशः भवति। आम्, कक्षायां कोऽपि न सूत्रं अहमपि तादृशं चिन्तयामि। अतः अत्र त्यक्तव्यं खलु सर्वाणि सूत्राणि। अत्र पाठः झटिति अत्र गच्छेम। मम चिन्तनमस्ति महोदय, यदि वयं समासानां विषयं स्वीकृत्य तत्र यदि अभ्यासम् आरम्भं कुर्मः चेत् तत्र अभ्यासं भवति। तत्र किञ्चित् छात्राणां मनसि क्लेशः अस्ति। तत्र यदि भवती सूत्रं किम् अस्ति इति वक्तुम् इच्छति चेत् वदतु, नो चेत् समासानां विषये किञ्चित् अभ्यासं कारयतु। इदानीम् अत्र वक्तव्यम् इति अस्ति, पुनर्वक्तव्यम् इति अस्ति। अत्र वच् धातु एव, वच् धातु किमर्थम् अत्र वक् इति आगच्छति इति अत्र विवक्षा भवितव्यमेव। एतत् करणीयमेव। वच् इति वच् इति धातु अस्ति, वक् इति किमर्थम् आगच्छति इति प्रश्नः उदेति खलु। अत्र कारणं अत्र किम् अस्ति, अत्र शिक्षणं भवितव्यमेव इति मम चिन्ता। अस्तु, इदानीम् अत्र झटिति गच्छेम पाठविषये। इदानीम् अत्र कुर्वन्तु बहुवचनं तावदेव। अनन्तरम् अत्र संस्कृतपुस्तकानि रामायणं महाभारतम् इत्यादिकं पठितुं प्रयत्नं च कुर्वन्तु। अत्र सावधानतया एतदपि पठितुं शक्यते चेत् अत्र अवगन्तुं शक्यते एव इतोपि। अनन्तरं भाषास्थितिः भवतां भवतु इति आशास्महे। अत्र अपि व्याकरणं भवति, आशास्महे इति। अत्र इच्छन्ति चेत् अत्र अष्टाध्यायी.com मध्ये गच्छतु। अनन्तरम् अत्र एतत् विषये किञ्चित् इतोपि व्याकरणविषयम् अपि पठितुं शक्यते एव। अत्र सुधा भगिनी पठतु सुभाषितानि। सुधा भगिनी अस्ति वा? आं महोदय, न दृश्यते महोदय। भवन्तः समीपे नास्ति वा? पुस्तकम् अस्ति महोदय। अस्तु, अहम् अत्र पृष्ठसङ्ख्या इदानीं सुभाषितानि पठतु। आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः परं परोपकारार्थं यो जीवति स जीवति। अत्र पदविभागः अपि पठतु।
पदविभागः आत्मार्थं जीवलोके अस्मिन् कः न जीवति मानवः परं परोपकारार्थं यः जीवति सः जीवति। अन्वयः अपि अन्वयः अस्मिन् जीवलोके आत्मार्थं कः मानवः न जीवति परं यः परोपकारार्थं जीवति सः जीवति। तात्पर्यम् नदीषु जलं भवति परन्तु नद्यः स्वयमेव तत् जलं कदापि न पिबन्ति। वृक्षेषु फलानि भवन्ति ते वृक्षाः अपि स्वयमेव तानि फलानि कदापि न खादन्ति। वर्षणेन सस्यानि यथा सम्यक् प्रवृद्धानि भवेयुः तथा कुर्वन्ति मेघाः परन्तु ते स्वेन वर्धितानि सस्यानि स्वयमेव न खादन्ति। एवमेव सज्जनाः स्वसमीपे विद्यमानानां सम्पत्तीनाम् उपयोगं स्वयं न कुर्वन्ति अपि तु परोपकारार्थमेव तासां विनियोगं कुर्वन्ति। अत्र सुभाषितानि अस्ति। प्रथमम् अत्र एकं सुभाषितानि आगच्छति चेत् प्रथमं किं करणीयं चेत् पदविभागः करणीयम्। अत्र आत्मार्थं जीवलोके अस्मिन् इति अस्ति। अत्र को कः न जीवति मानवः परं परोपकारार्थम् अनन्तरं यः जीवति सः जीवति। जीवने परोपकारार्थम् अन्येषां कृते कार्यं करोति अनन्तरम् अत्र साहाय्यमपि करोति सः एव जीवति। एतत् सुभाषितानि एतदेव। अस्मिन् जीवलोके आत्मार्थं कः मानवः न जीवति परं यः परोपकारार्थं जीवति सः एव जीवति। इदानीम् अत्र एतत् परोपकारार्थम् इति प्रश्नः एव भवति। अहं मम पतिः मम पुत्राः मम पुत्र्यः तावदेव परोपकारार्थम्। ओ नेबर्स् अस्ति वा अत्र किमपि अस्माकं कृते किमपि अत्र कार्यं साहाय्यं कर्तुं न शक्यते एव। अत्र भगवद्गीतायाम् अपि अस्ति स्वधर्मं निधनं श्रेयः इति भगवान् उक्तवान्। भवन्तः कृते कार्यं करोति एतत् पर्याप्तम् इति सः उक्तवान्। अतः एतदेव श्रेयस् भवति। अन्येषां कृते किमपि कार्यं अहं न कर्तुं शक्यते इति यः वदति तत्र मनुष्येषु त्रिविधाः मनुष्याः सन्ति। उत्तमजनाः मध्यमजनाः अधमजनाः इति अस्ति। उत्तमजनाः अन्येषां कृते कार्यं करोति एव परोपकारार्थम् इदं शरीरम् इति। मध्यमः चिन्तयति इदानीम् अहं तस्य कृते साहाय्यं करोति चेत् अनन्तरम् अत्र किमपि क्लेशः भवति चेत् सः अस्माकं कृते साहाय्यं करोति वा न करोति वा इति चिन्तयति। एतत्तु मध्यमः। उत्तमजनाः मध्यमजनाः अनन्तरम् अधमजनाः किमपि न करोति एव। मम पतिः मम पुत्रः मम पुत्री तावदेव अन्येषां कृते साहाय्यं न करोति। परन्तु अत्र तात्पर्यं किम् अस्ति? जलं नदीषु सन्ति एव परन्तु ते न अत्र पिबन्ति। अनन्तरं फलाः अपि अस्ति वृक्षाः अपि सन्ति एतत् स्वयं न खादन्ति स्वयं न पिबन्ति। अतः किमपि सस्यानि वर्धन्ते चेत् सस्यानि इत्युक्ते अत्र किं सीरियल्स् पल्सस्
एतत् सर्वाणि अत्र सस्यानि स्वयमेव न खादन्ति, अस्माकं कृते एव एतत् सर्वं भवन्ति। एवमेव सज्जनाः स्वसमीपे विद्यमानानां सम्पत्तीनाम् उपयोगं स्वयं न कुर्वन्ति, सज्जनाः एव, एतत् उत्तमजनाः, अपि तु परोपकारार्थम् इदमेव तासां विनियोगं कुर्वन्ति, डिस्ट्रिब्यूशन्। अस्तु, इदानीम् अत्र काव्यकथा अस्ति, अत्र हर्षा भगिनी पठतु। हर्षा भगिनी अस्ति वा? अस्तु, अत्र प्रशान्त पूर्व महोदय पठतु। ओके काव्यकथा पठतु। पूर्वपाठेषु पञ्चानां काव्यानां मध्ये रघुवंशस्य, शिशुपालवधस्य, किरातार्जुनीयस्य, किरातार्जुनीयस्य च कथा ज्ञाता। कोविद पाठेषु कुमारसम्भव महाकाव्यस्य नैषधीयचरित महाकाव्यस्य च कथां प्रदर्शयामः। संग्रहरूपेण अत्र कथा दीयते। विस्तरेण कथां पठितुं भवन्तः प्रयत्नं कुर्वन्तु। उत्तमम्। अत्र रचयिता कः रघुवंशस्य? कोऽपि? कालिदासः। उत्तमं, कालिदासः एव। अत्र पूर्वपाठेषु पञ्चानां महाकाव्यानां मध्ये रघुवंशस्य, शिशुपालवधस्य, किरातार्जुनीयस्य एतत् विषये कथा ज्ञाता एव। इदानीम् अत्र कोविदपाठेषु कुमारसम्भव महाकाव्यस्य नैषधीयचरितमपि, नल दमयन्ति विषये नैषधीयचरितम्। अत्र केन रचितं नैषधीयचरितम्? हर्षमहाराजस्य। अनन्तरं च कथां प्रदर्शयामः। अनन्तरं सङ्ग्रहरूपेण अत्र कथा दीयते। विस्तरेण कथां पठितुं भवन्तः प्रयत्नं कुर्वन्तु। इदानीम् अत्र हर्षा भगिनी पठितुं शक्यते वा? आम्। पठतु। कुमारसम्भव महाकाव्यं कालिदासेन विरचितम्। अस्मिन् महाकाव्ये 17 सर्गाः सन्ति। लोककण्टकस्य तारकासुरस्य संहाराय शिवपार्वत्योः विवाहः, कुमारजननं, तारकासुरस्य वधः एते विषयाः अत्र उपवर्णिताः। अत्र किम् अभवत्? प्रयत्नं करोतु। प्रथमपङ्क्तिः स्वीकृत्य अर्थं वदतु। अर्थं कुमारसम्भव इति महाकाव्यं कालिदासेन लिखितम्। उत्तमम्। अग्रे? अस्मिन् महाकाव्ये 17 सर्गाः सन्ति। कुमारसम्भव महाकाव्ये 17 सर्गाः मीन्स् अध्यायः या प्रकरणाः सन्ति। अग्रे? लोककण्टकस्य तारकासुरस्य संहाराय शिवपार्वत्योः विवाहः भवति। तावत्पर्यन्तं वदतु, अर्थं वदतु तावत्पर्यन्तं। लोककण्टकस्य सः
कण्ठः इव तिष्ठति लोके या या सः तारकासुरः सुर अतः तारकासुर लोक कंटकः संहरणार्थम् अत्र संहार शिवपार्वत्योः विवाहः भवति। अत्र किम् अस्ति अत्र वागर्ता इव सम्पृक्तौ वागर्त इव प्रतिपत्तये जगतपितरौ वन्दे पार्वती परमेश्वरौ इति अस्ति। यत्र शब्दः भवति वाक् अनन्तरम् अत्र अर्थम् अत्रापि वाच्य एव शब्दम् वाच्य एव वाक् इति किमर्थं भवति चेत् अत्र चोः कुः इति सूत्रेण एव वाक् इति भवति। यत्र यत्र वाक् अस्ति तत् समये शब्दः अपि क्रमेण भवति। वागर्ता इव सम्पृक्तौ वागर्त इव प्रतिपत्तये कथं भवति जगतपितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरः एव अत्र अर्थं शब्दं भवति क्रमेण अत्र मिलित्वा एव भवति। अतः अत्र शिवपार्वत्योः विवाहः करणीयमेव। किमर्थं चेत् अत्र तारकासुरः कण्ठः इव तिष्ठति लोके तस्य संहरणार्थं शिवपार्वत्योः विवाहः करणीयः। अतः एव अत्र कुमारसम्भवम् सम्भवम् इत्युक्ते इन्सिडेण्ट् कुमारः इत्युक्ते श्रवणः एव। अग्रे पठतु कुमारजननं तारकासुरस्य वधः एते विषयाः अत्र उपवर्णिताः। सो अत्र किं किम् अभवत् प्रथमं कुमारजननं भवति कुमारस्य तारकासुरस्य वधः अपि भवति अनन्तरम् एते विषयाः अत्र उपवर्णिताः इति अस्ति। अनन्तरम् अत्र सुधा भगिनी पठतु अग्रे हिमालयः पर्वतानां राजा सः उत्तरभागे भूम्याः मानदण्डः इव शोभते अनेकानि रत्नानि औषधयः च तत्र सन्ति महापर्वते अलङ्कारवस्तूनि सम्भवन्ति देवताः तैः वस्तुभिः एव स्वशरीरम् अलङ्कुर्वन्ति हिमालयस्य सरोवरेषु मनोहराणि पद्मानि भवन्ति सप्तर्षयः स्वयम् आगत्य पूजायै तानि नयन्ति। प्रतिपङ्क्तिः स्वीकृत्य अर्थं वदतु। हिमालयः पर्वतानां राजा सर्वे पर्वतानां राजा हिमालयः आसीत् सः हि उत्तरभागे भूम्याः मानदण्डः इव शोभते मानदण्डः भूम्या उत्तरभागे भारतदेशस्य उत्तरभागे सः हिमालयः भूम्याः उत्तरभागे भूम्याः मेदिन्याः मानदण्डः इव शोभते प्रकाशनं शोभते इस् प्रकाशनं मानदण्डः दण्डः like a chain एतु न जानामि महोदये मानदण्डः अनेकानि रत्नानि औषधयः च तत्र सन्ति अनेकानि रत्नानि precious stones औषधयः medicinal herbs I suppose तत्र
हिमालय तत्र भूम्याः सन्ति महापर्वते अलङ्कारवस्तूनि सम्भवन्ति सज्जनवस्तूनि महापर्वते आं महोदय मानदण्डः इति अस्माकं कृते मापनम् अस्ति खलु मापनं दण्डः स्केल् अस्ति मापनदण्डः इत्युक्ते सः एव तिष्ठति अत्र उत्तरभागे भूम्याः बाणदण्डः इव शोभते अनन्तरम् अत्र अनेकानि रत्नानि अत्र औषध्यः तत्र एव सञ्जीवी अत्र पर्वतमपि अस्ति तत्र सन्ति अनन्तरं महापर्वते अलङ्कारवस्तूनि सम्भवन्ति बहवः तिष्ठन्ति एव अत्र देवताः तैः वस्तुभिः एव शरीरम् अलङ्कुर्वन्ति बहवः सन्ति अत्र रत्नानि अनेकानि रत्नानि इति अत्र कवयः अपि वर्णनं कुर्वन्ति अत्र हिमालये मले अत्र रत्नानि भवन्ति इति उक्तवन्तः अनन्तरं हिमालयस्य सरोवरेषु सरीत् अत्र अस्ति रिवर्स् मनोहराणि पद्मानि अपि भवन्ति पद्मानि अत्र सुन्दराणि कमलानि अपि भवन्ति अत्र सप्त ऋषयः अत्र किं भवति गुणसन्धिः भवति अतः एव सप्त ऋषयः अर् भवति ऋकारस्य स्थाने अर् भूत्वा सप्त ऋषयः स्वयम् आगत्य पूजायै तानि नयन्ति अत्र कुर्वन्ति कार्यं कुर्वन्ति इति अस्तु इदानीम् अत्र 9:00 अभवत् अत्र मङ्गलश्लोकं कोऽपि वक्तुम् इच्छति चेत् वदतु सर्वे भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ सर्वेभ्यः नमस्कारः धन्यवादः अग्रिमवर्गे मिलिष्यामः धन्यवादः धन्यवादः भानुमहोदय नमस्ते भानुमहोदय पुनः स्वागतं महोदय भानुमहोदय मे I speak in English संस्कृते अस्तु वदतु I'm still in Chicago I'll be returning next month July by 18th I'll be back in India Mahoday